ॐ श्री हरये नमः। अथ श्रीमन्नारायणीये एकोनविंशं दशकं प्रचेतसां कथावर्णनं। पृथोस्तु नप्ता पृथुधर्मकर्मटः प्राचीनबर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत् करुणाङ्कुरानिव पितुः सिसृक्षा निरतस्य शासनात् भवत्तपस्या निरता दशापिते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरं तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशत् भक्ततमस्तवस्तवं स्तवं जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसादमीष्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषाम् अतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मतां ययौ। कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिः उदञ्चितद्युतिः प्रचेतसां तावत् अयाचतामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतिश्च कामदा। अवाप्य कान्तां तनयां महीरुहां तयारमध्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधादहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयाम् अवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविदः त्वमीश वातालयनाथ पाहि माम्। ॐ श्री हरये नमः। अथ श्रीमन्नारायणीये एकोनविंशं दशकं समाप्तम्।